सहचारी ज्येष्ठगोपालः। गोपालः निर्धनविधवायाः अल्पवयस्कः पुत्रः। तेन बाल्ये एव पितृवियोगः प्राप्तः आसीत्। गृहस्य पृष्ठतः अल्पा भूमिः आसीत्। तत्र गोपालस्य माता शाकान् वर्धयति स्म। तस्याः गृहे तन्तुनिर्माणयन्त्रम् आसीत्। वणिक् कश्चित् तस्यै कार्पासं ददाति स्म। ततः सा तन्तुं निर्माय तस्मै ददाति स्म। भृतिरूपेण सा तण्डुलं प्राप्नोति स्म। एवं सा विविधैः प्रकारैः अल्पाल्पं धनं सम्पादयन्ती स्वस्य पुत्रस्य च उदरपोषणं करोति स्म। व्यक्तिद्वये तस्याः विशेषप्रीतिः आसीत्। प्रीतिपात्रयोः अन्यतरः आसीत् पुत्रः गोपालः। अपरश्च आराध्यदेवः भगवान् गोपालः। तम् अपि पुत्रप्रेम्णा एव पश्यन्ती आराधयति स्म सा। गोपालः विद्यालयगमनम् आरब्धवान्। मातुः मनसि आशा आसीत्, मम पुत्रः अक्षराभ्यासादिकं कृत्वा रामायणकथां, महाभारतकथां, पुराणकथाः च पठित्वा मां श्रावयेत् इति। अत्रान्तरे बालगोपालेन एका समस्या सम्मुखीकरणीया अभवत्। विद्यालयप्राप्त्यर्थं तेन एकं लघु अरण्यम् अतिक्रमणीयं भवति स्म। वृक्षैः आवृते अरण्यमार्गे तेन एकाकिना गन्तव्यं भवति स्म। एवं गमनसमये सः महतीं भीतिम् अनुभवति स्म। पुत्रस्य समस्यां ज्ञात्वा माता धैर्यवचनानि उक्तवती। पुत्र, अलं भीत्या, भवतः अग्रजः कश्चन तस्मिन् अरण्ये निवसति। तस्य नाम अपि गोपालः इत्येव। यदा भीतिः भवति तदा भवान् उच्चैः तम् आह्वयतु। तदा सः निश्चयेन भवतः साहाय्यं करिष्यति इति। मया नाज्ञातम् एव आसीत् एतत्। एकाकितया अरण्ये वसन् सः किं वा करोति इति कुतूहलेन पृष्टवान् गोपालः। सः तत्र गोपालनं कुर्वन् कालं यापयति, वेणुवादनेन मनः विनोदयति च इति उक्तवती माता। अनन्तरदिने विद्यालयं प्रति गमनसमये गोपालः अवधानपूर्वकं परिशीलितवान्। कुतश्चित् वेणुवादनं श्रूयेत वा इति। वस्तुतः तेन वेणुनादः श्रुतः। आरम्भे सः क्षीणः आसीत्, अनन्तरकाले सः स्फुटः जातः। तादृशं सुमधुरनादं सः इतः पूर्वं न श्रुतवान् आसीत्। अये गोपालाग्रज, कुत्र अस्ति भवान्? अहं भवतः अनुजः वदामि। निर्जने अरण्ये एकाकिता कारणतः भीतिः मम। भवता कुतो वा मया सह न आगन्तव्यम् इति उच्चस्वरेण अवदत् गोपालः। अनन्तरक्षणे एव पृष्ठभागतः नूपुरनादः श्रुतः। किञ्चिज्ज्येष्ठः बालः तस्य पार्श्वे अतिष्ठत्। तौ वार्तालापं कुर्वन्तौ अरण्यम् अतिक्रान्तवन्तौ। अरण्यक्रमणस्य अनन्तरं ज्येष्ठगोपालः अवदत्, अहं सदा कार्यव्यग्रः भवामि। अतः महती भीतिः यदा भवति तदा माम् आह्वयतु इति। भवतः परिचयः अद्य जातः, अतः इतः परम् अत्र मम भीतिः न भवेत्। तथापि अहं तु भवन्तं सदा स्मरामि इति मौग्ध्येन अवदत् बालगोपालः। युक्तमेतत् इति मन्दहासपूर्वकं ज्येष्ठगोपालः अवदत्। अरण्यक्रमणसमये मम भीतिः न भवेत् चेदपि एकाकितया गमने नीरसता तु स्यात् एव। अतः यदा मया स्मर्यते तदा किं भवान् मत्समीपम् आगच्छेत्, येन आवां जल्पन्तौ क्रीडन्तौ च सन्तोषेण गन्तुं शक्नुयाव
इति अपृच्छत् बालगोपालः। अस्तु तावत्, भवता सह क्रीडनं ममापि प्रियम् एव। अतः भवता यदा आहूयते तदा अवश्यम् उपस्थितः भविष्यामि इति अवदत् ज्येष्ठगोपालः। ततः आरभ्य गोपालः प्रतिदिनं ज्येष्ठगोपालेन क्रीडनम् आरब्धवान्। अतः घनारण्ये सञ्चारे इदानीं तस्य भीतिः न भवति स्म। गोपालः मातरं प्रवृत्तं समग्रं निवेदितवान्। नूतनमित्रस्य प्राप्तिं, तेन सह क्रीडनं चापि सहर्षं निवेदितवान्। एतत् श्रुत्वा सा मुखं परिवृत्य आनन्दाश्रूणि स्रावितवती। आराध्यदेवाय पूर्णमनसा कृतज्ञतां समर्पितवती च। कदाचित् आचार्यस्य पितुः श्राद्धदिनम् आगतम्। तन्निमित्तं सर्वैः छात्रैः स्वगृहात् किमपि आनीय दातव्यम् आसीत्। एषा गुरुकुलस्य परम्परा। गोपालः स्वगृहस्य दारिद्र्यं जानाति स्म। आचार्याय दातुं योग्यं गृहे किमपि नास्ति इति अवगच्छन् सः मातरं किमपि न उक्तवान् एव। किन्तु तस्य मनसि खेदः तु आसीत्। गुरवे किमपि दातुम् असमर्थः छात्रः अहम् एकः एव इति। तस्मिन् दिने अरण्यमार्गे ज्येष्ठगोपालः यथा पूर्वं मिलितः। सः बालकस्य गोपालस्य म्लानं मुखं दृष्ट्वा तस्य कारणम् अपृच्छत्। बालगोपालः स्वसमस्यां निवेदितवान्। तदर्थं खेदः किमर्थम्? अहम् एकं क्षीरपात्रं ददामि, भवान् तदेव गुरवे अर्पयतु इति उक्त्वा ज्येष्ठगोपालः एकं क्षीरपात्रं बालगोपालाय दत्तवान्। एतस्मात् बालगोपालः नितरां सन्तुष्टः। विद्यालये छात्राः आत्मनानीतानि विविधानि उपायनानि गुरवे अर्पितवन्तः। नारिकेलानि, कदलीफलानि, तण्डुलः, गुडः इत्यादीनि तैः अर्पितानि। केचन धनम् अपि अर्पितवन्तः। बालः गोपालः क्षीरपात्रम् अर्पितवान्। गुरुः तत् स्वीकृत्य महापात्रे क्षीरं पातितवान्। किन्तु आश्चर्यं नाम रिक्तीकरणानन्तरं झटिति तत् लघु क्षीरपात्रं क्षीरेण पूर्णम्। गुरुः द्वितीयवारं रिक्तीकृतवान्। तदापि तथैव प्रवृत्तम्। पुनः पुनः एषा एव घटना आवृत्ता। एषा घटना आचार्ये आश्चर्यम् अजनयत्। सः विवेकी आसीत्। एतस्याः घटनायाः किमपि विशेषकारणम् अस्ति इति चिन्तयित्वा सः पात्रं प्रकोष्ठं प्रति नीतवान्। गोपालं तत्र आहूय सः अपृच्छत्, एतद् भवता कुतः प्राप्तम् इति। गोपालः सर्वं विस्तरेण निवेदितवान्। एतस्य श्रवणात् आचार्यः अवगतवान् यत् अरण्ये दृश्यमानः ज्येष्ठगोपालनामकः कः इति। किं भवान् तम् अग्रजं मह्यं दर्शयितुं शक्नुयात् इति कुतूहलेन अपृच्छत् आचार्यः। कुतो न, दर्शयिष्यामि एव इति सोत्साहम् अवदत् गोपालः। अनन्तरक्षणे एव गोपालः आचार्यः च अरण्यं गतवन्तौ। प्रतिदिनम् इव तस्मिन् अपि दिने गोपालः अग्रजम् उच्चैः आहूतवान्। किन्तु दीर्घकालः अतीतः चेदपि ज्येष्ठगोपालः प्रत्यक्षः नाजातः। आचार्यस्य नेत्राभ्याम् अश्रूणि निर्गतानि। एषा घटना बालगोपाले उद्वेगम् अजनयत्। सः उच्चस्वरेण अवदत्, अग्रज, किमर्थम् अद्य न आगतं भवता? मया बहुवारम् आहूतम्, बहुधा प्रतीक्षा अपि कृता, तथापि भवान् न आगतः। यदि भवता अत्र न आगम्यते तर्हि अग्रे कदापि पुनः कदाचिदपि भवता सह न क्रीडिष्यामि इति। तदा ज्येष्ठगोपालस्य स्वरः श्रुतः, मित्र,
यथा भवतः तथा ममापि क्रीडने महान् उत्साहः अस्ति एव, किन्तु अद्य कश्चन क्लेशः अस्ति, अतः आगच्छन्नास्मि। भवता सह स्थितस्य आचार्यस्य मद्दर्शने समुत्सुकता श्लाघनीया एव, किन्तु मद्दर्शनकालः न सन्निहितः, तेन प्रतीक्षा करणीया। तादृशः कालः कदाचित् तेन प्राप्यते एव, तावत् त्वरा न करणीया। योग्यतां वर्धयितुं तेन विशेषप्रयासः करणीयः इति। आचार्य, किं भवता श्रुतम्? इति गोपालः अपृच्छत्। न इति अवदत् आचार्यः। न श्रुतम् एव भवता? मया तु सुस्पष्टं सर्वं श्रुतम् इति वदन् गोपालः अग्रजेन उक्तं सर्वं गुरुम् उक्तवान्। सर्वं श्रुत्वा आचार्यः आनन्दाश्रूणि श्रावयन् अवदत्, वत्स, तस्य आदेशः भवद्वारा प्राप्तः यत् ततः एव अहं धन्यः अस्मि। मया वरः प्राप्तः इव। भवतः मातुः श्रद्धा निश्चयेन श्लाघ्या, भवतः प्रीतिः अपि स्तुत्यर्हा एव। इति कथा समाप्ता।